कृष्णा चौराष्टकम् व्रजे प्रसिद्धं नवनीतचोरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाया हृदयस्य चौरं नवाम्बुदश्यामलकान्तिचौरं पदाश्रितानां च समस्तचौरं चौरग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदाश्रितं यः करोति भिक्षुं पतिगेहहीनं केनाप्यहो भीषणचौर ईदृग् दुष्टः श्रुतो वा न जगत्त्रयेऽपि यदीयनामापि हरत्यशेषं गिरिप्रसारान् अपि पापराशीन् आश्चर्यरूपो ननु चौर ईदृग् दुष्टुः श्रुतो वा न मया कदापि धनं च मानं च ततेन्द्रियाणि प्राणां च हत्वा मम सर्वमेव पलायसे कुत्र धृतोऽद्य चौर त्वं भक्तिधाम्नासि मया निरुद्धः चिन्नत्सि घोरं यमपाशबन्धं भिनत्सि भीमं भवपाशबन्धं चिनत्सि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धं मन्मानसे तामसराशिघोरे कारागृहे दुःखमये निबद्धः लभस्व हे चौर हरे चिराय स्वचौर्यदोषोचितमेव दण्डं कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशदृढबन्धननिश्चलः सन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्वचौरहृदयान् न हि मोचयामि।